द्वादशोऽध्याय देवी चरितमाहात्म्यं। देव्युवाच एभिस्तवैश्च मां नित्यं स्तोक्षते यः समाहित तस्याहं सकलां बाधां नाशयिष्याम्य संशयं। मधुकैडभनाशं च महिषासुरघातनं कीर्तयिष्यन्ति ये तद्वद् वधं शुम्भनिशुम्भयोः। अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसा श्रोक्ष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमं। न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापद न भविष्यति दारिद्र्यं न चैवेष्टवियोजनं। शत्रुतो न भयं तस्य दस्युतो वा न राजदः न शस्त्रानलतो यौघात् कदाचित् सम्भविष्यति। तस्मान्ममैतन्माहात्म्यं पठितव्यं समाहितै श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं महत्। उपसर्गानशेषांस्तु महामारी समुद्भवान् तथा त्रिविधमुत्पादं माहात्म्यं शमयेन्मम। यत्रेतत् पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्ष्यामि सान्निध्यं तत्र मे स्थिरम्। बलिप्रदाने पूजायाम् अग्निकार्ये महोत्सवे सर्वं ममैदच्चरितम् उच्चार्यं श्राव्यमेव च। जानता वापि बलिपूजां तथा कृतां प्रतीचिक्ष्याम्यहं प्रीत्या वह्निहोमं तथा कृतम्। शरत्काले महापूजा क्रियते या च वार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधा विनिर्मुक्तो धनधान्यसुतान्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः। श्रुत्वा ममैतन्माहात्म्यं तथा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान्। रिभवः संक्षयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलं पुंसां माहात्म्यं मम शृण्वतां। शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु माहात्म्यं शृणुयान्मम। उपसर्गाः शमं यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नं च निभृद्दृष्टं सुस्वप्नमुपजायते। बालग्रहाभिभूतानां बालानां शान्तिकारकं संघातभेदे च नृणां मैत्रीकरणमुत्तमम्। दुर्वृत्तानामशेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनादेव नाशनं। सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकं पशुपुष्पार्घधूपैश्च गन्धदीपैस्तदोत्तमैः विप्राणां भोजनैर्होमैः प्रोक्षणीयैरहर्निशम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या प्रीतिर्मे क्रियते सास्मिन् सकृदुच्चरिते श्रुते। श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम। युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणं तस्मिन् श्रुते वैरिकृतं भयं पुंसां न जायते। युष्माभिस्तुतयो याश्च ब्रह्मर्षिभिः कृताः ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम्। अरण्ये प्रान्तरे वापि दावाग्निः परिवारितः दस्युभिर्वा वृतशून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः। राज्ञा क्रुद्धेन च ज्ञप्तो बध्यो बन्धगदोऽपि वा आघूर्णितो वा वातेन स्थितः पोते महार्णवे। पदर्सु चाभिशस्त्रेषु संग्रामे भृशदारुणे सर्वाबाधासु घोरासु वेदनाभिर्दिदोऽपि वा स्मरन् ममैदच्चरितं नरो मुच्येदसङ्कटात् मम प्रभावात् सिंहाद्या दस्यवो वैरिणस्तथा। दूरादेवा पलायन्ते स्मरदश्चरितं मम। ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयता। तेऽपि देवा निरातङ्का स्वाधिकारान् यथा पुरा यज्ञभागभुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौ युधि जगद्विध्वंसके तस्मिन् महोग्रे तुलविक्रमे। निशुम्भे च महावीर्ये शेषाः पातालमाययुः एवं भगवती देवी सा नित्या पुनः पुनः
सम्भूय कुरुदे भूप जगदः परिपालनं तयेतन्मोह्यदे विश्वं सैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टा ऋद्धिं प्रयच्छति व्याप्तं तयेदत्सकलं ब्रह्माण्डं मनुजेश्वर महाकाल्या महाकाले महामारी स्वरूपया सैव काले महामारी सैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदाग्रहे स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदागृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते स्तुता सम्पूजिता पुष्पैर्धूपगन्धादिभिस्तथा ददाति वित्तं पुत्रांश्च मदिं धर्मे गतिं शुभाम् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये देवीचरितमाहात्म्यं नाम द्वादशोऽध्यायः। त्रयोदशोऽध्यायः सुरथवैश्ययो वरप्रदानं। ऋषिरुवाच एतत्ते कथितं भूप देवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी ययेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिन मोह्यन्ते मोहिताश्चैव मोहमेक्ष्यन्ति चापरे तामुपेहि महाराज शरणं परमेश्वरीम् आराधिता सैमदृणां भोगस्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरथः स नराधिप प्रणिपत्य महाभागं तं ऋषिं संशितव्रतं निर्वृणोति ममत्वेन राज्यापहरणेन च जगाम सद्यस्तवसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाया नदीपुलिनमास्थिता स च वैश्यस्तपस्तेपे देवी सूक्तं परं जपन् तौ तस्मिन् पुलिने देव्या कृत्वा मूर्तिं महीमयीम् अर्हणां चक्रतुस्तस्य पुष्पधूपाग्नितर्पणैः निराहारो यदाहारो तन्मनस्को समाहितौ ददुदुस्तौ बलिं चैव निजगात्रासृक्षितम् एवं समाराधयदो त्रिभिर्वर्षैर्यदात्मनोः परिदुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका देव्युवाच यत्प्रार्थ्यते त्वया भूप त्वया च कुलनन्दन मत्तस्तत्प्राप्यतां सर्वं परिदुष्टा ददामि वां मार्कण्डेय उवाच ततो वव्रे नृपो राज्यम् अभिभ्रंशन्यजन्मनि अत्रापि च निजं राज्यम् अधशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वव्रे निर्विण्णमानस ममेत्यहमिति प्राज्ञ सङ्गविच्युतिकारकम् देव्युवाच स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपून् स्खलितं तव तत्र भविष्यति मृतश्च भूय सम्प्राप्य जन्मदेवाद्युवस्वदः सावर्णिको नाम मनु भवान् भुवि भविष्यति वैश्यवर्य त्वया यश्च वरोऽस्मत्तोऽभिवाञ्छितः तं प्रयच्छामि संसिद्धिः तव ज्ञानं भविष्यति मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरं विभुवान्दर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता एवं देव्या वरं लब्ध्वा सुरदक्षत्रियर्षभः सूर्याज्जन्म समासाद्य सावर्णिर्भविता मनुः इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी माहात्म्ये सुरथवैश्ययोर्वरप्रदानं नाम त्रयोदशोऽध्यायः। दुर्गासप्तशती सम्पूर्णं। शिवमस्तु। तान्त्रिकं देवीसूक्तम्। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः। ज्योत्स्नायै चेन्दुरूपिण्यै सुखायै सततं नमः। कल्याण्यै प्रणतावृद्ध्यै सिद्ध्यै कूर्म्यै नमो नमः। नैऋत्यै भूप्रतां लक्ष्म्यै शर्वाण्यै ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्यै
ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अधिसौम्यादिरौद्रायै नदास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानामखिलेषु या भूतेषु सततं तस्यै व्याप्त्यै देव्यै नमो नमः चिदिरूपेण या कृष्णमेतद्व्याप्य स्थिता जगत् नमस्तस्यै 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 नमो नमः स्तुतासुरैः पूर्वमभीष्टसंश्रयात् तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा नः शुभहेतुरीश्वरी शुभानि भद्राण्यभिहन्तु चावद या साम्प्रतं चोद्धतदैत्यतापितैः अस्माभिरीश च सुरैर्नमस्यते याजस्मृता तत्क्षणमेव हन्ति नः सर्वावधो भक्तिविनम्रमूर्तिभिः इति तान्त्रिकं देवी सूक्तम् रहस्यत्रयम् प्राधानिकरहस्यं राजोवाच भगवन्नवतारा मे चण्डिकायास्त्वयोदिताः एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि आराध्यं यन्मया देव्यः स्वरूपं येन तद्विज इति न ब्रूहि सकलं यथावत् प्रणतस्य मे ऋषिरुवाच इदं रहस्यं परमम् अनाख्येयं प्रयक्षते भक्तोऽसीति न मे किञ्चित् तवावाच्यं नराधिप सर्वस्याद्या महालक्ष्मी त्रिगुणा परमेश्वरी लक्ष्यालक्ष्यस्वरूपा सा व्याप्य कृष्णं व्यवस्थिता मातुलिङ्गं यदां खेडं पानपात्रं च बिभ्रति नागं लिङ्गं च योनिं च बिभ्रति नृपमूर्धनि
तप्तकाञ्चनवर्णाभा तप्तकाञ्चनभूषणा शून्यं तदखिलं स्वेन पूरयामास तेजसा शून्यं तदखिलं लोकं विलोक्य परमेश्वरी बभाररूपमवरं तमसा केवलेन हि सा भिन्नाञ्जनसङ्काशा दंष्ट्राज्जितवरानना विशाललोचना नारी बभूव तनुमध्यमा खड्गपात्रशिरःखेडै अलङ्कृतचतुर्भुजा कबन्धहारं शिरसा बिभ्राणा शिरसां स्रजम् सा प्रोवाच महालक्ष्मीं तामसी प्रमदोत्तमा नाम कर्म च मे माता देहि तुभ्यं नमो नमः तां प्रोवाच महालक्ष्मी तामसीं प्रमदोत्तमां ददामि तव नामानि यानि कर्माणि तानि ते महामाया महाकाली महामारी क्षुधा तृषा निद्रा तृष्णा चैकवीरा कालरात्रिर्दुरत्यया इमानि तव नामानि प्रतिपाद्यानि कर्मभिः येभिः कर्माणि ते ज्ञात्वा योद्धीते सोऽश्नुते सुखम् तामित्युक्त्वा महालक्ष्मी स्वरूपममरं नृप सत्त्वाख्येनादिशुद्धेन पुनरेन्दुप्रभं दधौ अक्षमालाङ्कुशधरा वीणापुस्तकधारिणी सा बभूव वरा नारी नामान्यस्यै च सा ददौ महाविद्या महावाणी भारती वाक्सरस्वती आर्या ब्राह्मी कामधेनु वेदगर्भाजधीश्वरी अधोवाच महालक्ष्मीर्महाकाळीं सरस्वतीं युवां जनयतां दिव्यौ मिथुने स्वानुरूपदः इत्युक्त्वा ते महालक्ष्मी ससर्ज मिथुनं स्वयं हिरण्यगर्भौ रुजिरौ स्त्रीपुंसौ कमलासनौ ब्रह्मन्निधे विरिञ्चेति धातरित्याह तं नरं श्रीपद्मे कमले लक्ष्मीत्याहमादा स्त्रियं च तां महाकाली भारती च मिथुने सृजति स्मः एतयोरपि रूपाणि नामानि च वदामि ते नीलकण्ठं रक्तबाहुं श्वेताङ्गं चन्द्रशेखरं जनयामास पुरुषं महाकाली सितां स्त्रियं स रुद्रशङ्करस्थाणुः कबर्दी च त्रिलोचन त्रयी विद्या कामधेनु शास्त्री भाषा स्वराक्षरा सरस्वती स्त्रियं गौरीं कृष्णं च पुरुषं नृप जनयामास नामानि तयोरपि वदामि ते विष्णुः कृष्णो ऋषिकेशो वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी सुभगा शिवा एवं युवदयः सद्यः पुरुषत्वं प्रवेदिरे चक्षुष्मन्दोऽनुपश्यन्ति नेतरे तद्विदो जनाः ब्रह्मणे प्रददौ पत्नीं महालक्ष्मीर्नृपत्रयीं रुद्राय गौरीं वरदां वासुदेवाय च श्रियं स्वरया सह सम्भूय विरिञ्जोण्डमजीजनत बिभेद भगवान् रुद्रस्तद गौर्या सह वीर्यवान् अण्डमध्ये प्रधानाधिकार्यजातमभून्नृप महाभूतात्मकं सर्वं जगत्स्थावरजङ्गमं पुपोष पालयामास तल्लक्ष्म्या सह केशव संजहार जगत्सर्वं सह गौर्या महेश्वरः महालक्ष्मीरेव मता राजन् सर्वेश्वरेश्वरी निराकाराच्च साकारा सैव नानाभिधानभृत नामान्तरैर्निरूप्यैषा नाम्ना नान्येन केनचित् इति रहस्यत्रये प्राधानिकरहस्यं वैकृतकरहस्यम् ऋषिरुवाच त्रिगुणा तामसी देवी स्वात्विकी या त्रिधोदिता सा शर्वा चण्डिका दुर्गा भद्रा भगवतीर्यते योगनिद्राहरेरुक्ता महाकाली तमोगुणा मधुकैडभनाशार्थं यां तुष्टावाम्बुजासनः दशवक्त्रा दशभुजा दशपादाञ्जनप्रभा विशालया राजमाना त्रिंशल्लोचनमालया स्फुरद्दशनदंष्ट्राभा भीमरूपा विभूमिपा रूपसौभाग्यकान्तीनां सा प्रतिष्ठा महाश्रियाम् खड्गबाणगदाशूलशङ्खचक्रभुषुण्डिभृत् परिघं कार्मुकं शीर्षं निश्चोदद्रुधिरं दधौ एषा सा वैष्णवी माया महाकाली दुरत्यया आराधिता वशीकुर्यात् पूजा कर्तुश्चराचरम् सर्वदेवशरीरेभ्यो याविर्भूतामिदप्रभा त्रिगुणा सा महालक्ष्मी साक्षान्महिषमर्धिनी श्वेतानना नीलभुजा सुश्वेतस्तनमण्डला
रक्तमध्या रक्तबाधा नीलजंघोरुन्मदा सुचित्रजघना चित्रमाल्याम्बरविभूषणा चित्रानुलेपना कान्तिरूपसौभाग्यशालिनी अष्टादशभुजा पूज्या सा सहस्रभुजा सती आयुधान्यत्र वक्षण्डे दक्षिणादः करक्रमाद् अक्षमाला च कमलं बाणोऽसिः कुलिशं गदा चक्रं त्रिशूलं परशु शङ्खो घण्टा च पाशकः अक्षमाला च कमलं बाणोऽसिः कुलिशं गदा चक्रं त्रिशूलं परशु शङ्खो घण्टा च पाशकः शक्तिर्दण्डश्चर्मचापं पानपात्रं कमण्डलुः अलङ्कृतभुजामेभियायुधैः कमलासनां सर्वदेवमयीमीशां महालक्ष्मीमिमां नृप पूजयेत् सर्वदेवानां स लोकानां प्रभुर्भवेत् गौरी देहाः समुद्भूता या सत्त्वैकगुणाश्रया साक्षात् सरस्वती प्रोक्ता शुम्भासुरनिबर्हिणी दधौ चाष्टभुजा बाणमुसले शूलचक्रभृत् शङ्खं घण्टां लाङ्कलं च कार्मुकं वसुधाधिपा एषा सम्पूजिता भक्त्या सर्वज्ञत्वं प्रयच्छति निशुम्भमथनी देवी शुम्भासुरनिबर्हिणी इत्युक्तानि स्वरूपाणि मूर्तीनां तव पार्थिव उपासनं जगन्मातुः पृथगासां निशामया महालक्ष्मीर्यदा पूज्या महाकाली सरस्वती दक्षिणोत्तरयो पूज्ये पृष्ठतो मिथुनत्रयं विरिञ्चिस्वरया मध्ये रुद्रो गौर्या च दक्षिणे वामे लक्ष्म्या ऋषिकेशः पुरतो देवतात्रयम् अष्टादशभुजा मध्ये वामे चास्या दशानना दक्षिणेष्टभुजा लक्ष्मी महतीति समर्चयेत् अष्टादशभुजा चैषा यदा पूज्या नराधिपा दशाननाच्चाष्टभुजा दक्षिणोत्तरयोस्तदा काला मृत्यु च सम्पूज्यो सर्वारिष्टप्रशान्तये यदा चाष्टभुजा पूज्या शुम्भासुरनिबर्हिणी नवास्याश्शक्तयः पूज्यास्तदा रुद्रविनायकौ नमो देव्या इति स्तोत्रैर्महालक्ष्मीं समर्चयेत् अवतारत्रयार्चायां स्तोत्रमन्त्रास्तदाश्रयाः अष्टादशभुजा चैषा पूज्या महिषमर्धिनी महालक्ष्मीर्महाकाली सैव प्रोक्ता सरस्वती ईश्वरी पुण्यपापानां सर्वलोकमहेश्वरी महिषान्तकरी येन पूजिता स जगत्प्रभुः पूजयेज्जगदां धात्रीं चण्डिकां भक्तवत्सलाम् अर्घ्यादिभिरलङ्कारै गन्धपुष्पैस्तदाक्षतैः धूपैर्दीपैश्च नैवेद्यैर्नानाभक्ष्यसमन्वितैः रुधिराक्तेन बलिना मांसेन सुरया नृपा प्रणामा चमनीयेन चन्दनेन सुगन्धिना सकर्पूरैश्च ताम्बूलैर्भक्तिभावसमन्वितैः वामभागेऽग्रदो देव्याच्छिन्नशीर्षं महासुरं पूजयन्महिषं च येन प्राप्तं सायुज्यमीशया दक्षिणे पुरतः सिंहं समग्रं धन्वमीश्वरं वाहनं पूजयेद्देव्या धृतं येन चराचरं यः कुर्यात् प्रयदो धीमान् तस्या एकाग्रमानसा ततः कृताञ्जलिर्भूत्वा स्तुवीतचरितैरिमयि एकेन वा मध्यमेन नैकेनेतरयोरिह चरितार्थं तु न जपेत दवंश्चिद्रमवाप्नुयात् प्रदक्षिणां नमस्कारान् कृत्वा मूर्धनि कृताञ्जलि क्षमाभयेज्जगद्धात्रीं मुहुर्मुहुरदिद्रिदः प्रतिश्लोकं च जुहुयात् पायसं तिलसर्पिषाम् जूहुयास्तोत्रमन्त्रैर्वा चण्डिकायै शुभं हवि नमो नमः पदैर्देवीं पूजयेत् सुसमाहित प्रयतः प्राञ्जलिप्रह्व प्रणम्यारोप्य चात्मनि सुचिरं भावयेदीशां चण्डिकां तन्मयो भवेत् एवं य पूजयेद्भक्त्या प्रत्यहं परमेश्वरीं भुक्त्वा कामान् यथा कामं देवी सायुज्यमाप्नुयात् यो न पूजयते नित्यं चण्डिकां भक्तवत्सलां भस्मीकृत्यस्य पुण्यानि निर्दहेत् परमेश्वरी तस्मात् पूजय भूपाल सर्वलोकमहेश्वरीम् अधोक्तेन विधानेन चण्डिकां सुखमाप्स्यसि इति रहस्यत्रये वैकृतिकरहस्यं मूर्तिरहस्यं ऋषिरुवाच
नन्दा भगवती नाम या भविष्यति नन्दजा सास्तुदा पूजिता भक्त्या वशीकुर्याज्जगत्त्रयं कनकोत्तमकान्ति सा सुकान्ति कनकाम्बरा देवी कनकवर्णाभा कनकोत्तमभूषणा कमलाङ्कुशपाशाब्जै अलङ्कृतचतुर्भुजा इन्दिरा कमला लक्ष्मी सा श्रीरुक्माम्बुजासना या रक्तदन्तिका नाम देवी प्रोक्ता मया नघ तस्या स्वरूपं वक्ष्यामि शृणु सर्वभयापहं रक्ताम्बरा रक्तवर्णा रक्तसर्वाङ्गभूषणा रक्तायुधा रक्तनेत्रा रक्तकेशादिभीषणा रक्ततीक्ष्णनखा रक्तदशना रक्तदन्तिका पदीं नारीवानुरक्ता देवी भक्तं भजेज्जनम् वसुधेवविशाला सा सुमेरुयुगलस्थनी दीर्घो स्थूलौ तावतीव मनोहरो कर्कशावधिकान्तौ तौ सर्वानन्दपयोनिधि भक्तान् सम्भाययेद्देवी सर्वकामदुःखौस्तनो खड्गं पात्रं च मुसलं लाङ्गलं च बिभर्ति सा आख्यादा रक्तचामुण्डा देवी योगेश्वरीति च अनया व्याप्तमखिलं जगत्स्थावरजङ्गमम् इमां य पूजयेद्भक्त्या स व्याप्नोति चराचरम् अनया व्याप्तमखिलं जगत्स्थावरजङ्गमम् इमां यः पूजयेद्भक्त्या स व्याप्नोति चराचरम् अधीदेय इमं नित्यं रक्तदन्त्यापपुस्तमं तं सा परिचरेद्देवी पदिं प्रियमिवाङ्गना शाकम्भरी नीलवर्णा नीलोत्पलविलोचना गम्भीरनाभित्रिवली विभूषिततनूदरी सुकर्कशसमोत्तुङ्गवृत्तपीनघनस्तनी मुष्टिं शिलीमुखा पूर्णं कमलं कमलालया पुष्पपल्लवमूलादि बलाढ्यं शाकसञ्चयं काम्यानन्दरसर्युक्तं चित्रुन्मृत्युज्जरापहं कार्मुकं जस्फुरत्कान्ति बिभ्रती परमेश्वरी शाकम्भरी सदाक्षी सा सैव दुर्गा प्रकीर्तिता विशोगा दुष्टदमनी शमनी दुरितापदाम् उमा गौरीं सदी चण्डी कालिका सापि पार्वती शाकम्भरीं स्तुवन् ध्यायन् जपन् सम्पूजयन् नमन् अक्षयमश्नुते शीघ्रम् अन्नपानामृतं फलं भीमापि नीलवर्णा सा दंष्ट्रादशनभासुरा विशाललोचना नारी वृत्तपीनपयोधरा चन्द्रहासं च डमरुं शिरः पात्रं च बिभ्रति एकवीरा कालरात्रि सैवोक्ता कामदास्तुता तेजोमण्डलदुर्धर्षा भ्रामरी चित्रकान्तिभृत् चित्रानुलेपना देवी चित्राभरणभूषिता चित्रभ्रमरपाणी सा महामारीति गीयते इत्येता मूर्तयो देव्या व्याख्याता वसुधाधिपा जगन्मातुश्चण्डिकायाः कीर्तिता कामधेनवा इदं रहस्यं परमं न वाच्यं कस्यचित् त्वया व्याख्यानं दिव्यमूर्तीनाम् अधीश्वावहितस्वयं तस्मात् सर्वप्रयत्नेन देवीं जप निरन्तरं सप्तजन्मार्जितैर्घोरै ब्रह्महत्या समैरपि नाममात्रेण मन्त्राणां मुच्यते सर्वकिल्बिषैः देव्या ध्यानं मयाख्यातं गुह्याद्गुह्यतरं महत् तस्मात् सर्वप्रयत्नेन सर्वकामफलप्रदम् एतस्यास्त्वं प्रसादेन सर्वमान्यो भविष्यसि सर्वरूपमयी देवी सर्वं देवीमयं जगत् अदोहं विश्वरूपां तां नमामि परमेश्वरीम् इति रहस्यत्रये मूर्तिरहस्यं गुह्यादिगुह्यगोप्त्रीत्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादान्महेश्वरी अनेन देवी माहात्म्यपारायणेन भगवती श्रीचण्डिका प्रीयताम् जपसमर्पणम् इतः पूर्वं प्राणबुद्धि देहधर्माधिकारद जाग्रत् स्वप्नसुषुप्ति अवस्थासु मनसा वाचा कर्मणा हस्ताभ्यां पद्भ्याम् उदरेण शिश्न्या यत्स्मृतं यदुक्तं यत्कृतं तत्सर्वं देव्यर्पणं भवतु स्वाहा साधु वा कर्म यद्यदाचरितं मया तत्सर्वं कृपया देवी गृहाणाराधनं मम ॐ तत्सत् ब्रह्मार्पणमस्तु अपराधशतं कृत्वा जगदम्बेति चोच्चरेत् यां गतिं समवाप्नोति न तां ब्रह्मादयः सुराः सापराधोऽस्मि शरणां प्राप्तस्तां जगदम्बिके
इदानीमनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानाद्विस्मृते भ्रान्त्या यन्न्यूनमधिकं कृतं तत्सर्वं क्षम्यतां देवि प्रसीद परमेश्वरी। अज्ञानाद्विस्मृते भ्रान्त्या यन्न्यूनमधिकं कृतं तत्सर्वं क्षम्यतां देवि प्रसीद परमेश्वरी। कामेश्वरी जगन्माता सच्चिदानन्दविग्रहे गृहाणाच्चामि मां प्रीत्या प्रसीद परमेश्वरी। सर्वरूपमयी देवी सर्वं देवीमयं जगत् अदोहं विश्वरूपां त्वां नमामि परमेश्वरीं। पूर्णं भवतु तत्सर्वं त्वत्प्रसादान्महेश्वरी। यदत्र पाठे जगदम्बिके मया विसर्गबिद्धं क्षरहीनमीरितम् तदस्तु सम्पूर्णदं प्रसादद सङ्कल्पसिद्धिश्च सदैव जायतां भक्त्या भक्त्यानुपूर्वं प्रसविकृतिवशात् व्यक्तमव्यक्तमम्ब तत्सर्वं साङ्गमास्तां भगवती त्वत्प्रसादात् प्रसीद। तत्सर्वं साङ्गमास्तां भगवती त्वत्प्रसादात् प्रसीद। प्रसादं कुरु मे देवी दुर्गे देवी नमोऽस्तु ते। इति अपराधक्षमापणस्तोत्रं समाप्तम्। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते। श्रीमहादेव्यै नमः।